नमो नमः। नमः सर्वेभ्यः। भवतां सर्वेषां हार्दं स्वागतम्। अधुना वयं कारकम् इत्यस्य प्रथमा पुनः द्वितीया इति उभयोः विभक्त्योः आधारेण प्रश्नानां समाधानं कुर्मः। अत्र 50 प्रश्नाः सन्ति। प्रत्येकमपि प्रश्नः परीक्षायाः उपयोगी वर्तते। अतः भवन्तः सावधानं किञ्चित् पश्यन्तु। यदि भवन्तः जानन्ति तर्हि अग्रे अग्रे चलन्तु। यदि एतत् न ज्ञायते तर्हि भवतां कृते आवश्यकम् अस्ति। अत्र प्रश्नाः सर्वासु परीक्षासु यथा आगच्छन्ति, अतः सर्वाः परीक्षाः मनसि निधाय अत्र प्रश्नाः निर्मिताः सन्ति। केचन प्रश्नाः सरलाः सन्ति, केचन कठिनाः अपि वर्तन्ते। यथा अत्र TGT, PGT, नेट्, JRF, SSB, OSSTT, कान्ट्राक्ट् टीचर्, शिक्षाशास्त्री प्रवेशिका परीक्षा, एन्ट्रान्स् एग्जाम्, विद्यावारिधि प्रवेशिका परीक्षा, प्रत्येकमपि परीक्षासु कारकम् आधारीकृत्य प्रश्नाः सम्भवन्ति। अतः अयं प्रयासः वर्तते भवतां सफलतायै। अत्र आधारग्रन्थः वैयाकरणसिद्धान्तकौमुदी अस्ति। अष्टाध्याय्याः पुनः बाबुराम सक्सेना इति ग्रन्थयोः अवलोकनं कृत्वा प्रश्नाः निर्मिताः वर्तन्ते। चलतु प्रथमं प्रश्नं पश्यामः। प्रथमः प्रश्नः अस्ति उच्चैः नीचैः अत्र इत्यादयः वर्तन्ते। तर्हि उच्चैः नीचैः अत्र इति अव्ययानि वर्तन्ते इति वयं जानीमः। तर्हि एतेषां कुत्र अन्तर्भावः भवति? नियतलिङ्गाः, अनियतलिङ्गाः, अलिङ्गाः, उपरोक्तं सर्वं। तर्हि अत्र अलिङ्गाः इति अन्तर्भवति। तटः, तटी, तटम् इत्यादयः वर्तन्ते। अत्र एकः एव शब्दः अस्ति तट इति। प्रातिपदिकं तु एकं, परन्तु त्रिषु लिङ्गेषु अन्तर्भावः भवति। तटः पुल्लिङ्गे, तटी स्त्रीलिङ्गे, तटं नपुंसकलिङ्गे। तर्हि अत्र लिङ्गं नियतं नास्ति। नियतं नास्ति चेत् अनियतं वर्तते। तर्हि अनियतलिङ्गाः। कृष्णः, श्रीः, ज्ञानम् इत्यादयः वर्तन्ते। कथं? नियतलिङ्गाः, अनियतलिङ्गाः, अलिङ्गाः, उपरोक्तं सर्वं। तर्हि अत्र कृष्णः, श्रीः, ज्ञानम् इत्यत्र लिङ्गस्य नियतता अस्ति। नियतं वर्तते लिङ्गं, निश्चितम् अस्ति। तर्हि नियतलिङ्गाः एते सन्ति। यतोहि कृष्णः पुल्लिङ्गे, श्रीः स्त्रीलिङ्गे, ज्ञानं नपुंसकलिङ्गे सर्वथा एव। तर्हि अत्र लिङ्गं निर्धारितं वर्तते, अतः नियतलिङ्गाः इमे वर्तन्ते। द्रोणो व्रीहिः यत् इत्यत्र प्रथमा वर्तते। प्रातिपदिकार्थमात्रे, लिङ्गमात्राधिक्ये, परिमाणमात्रे, वचनमात्रे। तर्हि द्रोणो व्रीहिः इत्यत्र प्रथमा परिमाणमात्रे वर्तते। द्रोणरूपकं यत् परिमाणं तत् परिच्छिन्नः व्रीहिः इत्यर्थः। परिच्छेद्यपरिच्छेदकभावेन अत्र व्रीहौ विशेषणमिति विवेकः उक्तमस्ति वृत्तौ। भवन्तः पठितवन्तः स्युः। तर्हि अत्र अग्रे चलामः। एकः, द्वौ, बहवः इत्यत्र प्रथमा वर्तते। कस्मिन् अर्थे वर्तते? तर्हि वचनमात्रे प्रथमा, यतोहि सङ्ख्यायाः ग्रहणं कृतं। तदनु श्रीः इत्यत्र प्रथमा। श्रीः नियतलिङ्गमस्ति। तर्हि नियतलिङ्गस्य पुनः अलिङ्गस्य, अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणमिति दत्तं। तर्हि अत्र प्रातिपदिकार्थमात्रे प्रथमा भवति, यतोहि नियतलिङ्गमस्ति। अलिङ्गानामपि तत्र अलिङ्गानां यथा उच्चैः इत्यत्र प्रथमा वर्तते प्रातिपदिकार्थमात्रे। परन्तु अत्र अलिङ्गानां नियतलिङ्गानां प्रथमाविभक्तिः भवति। प्रश्नः एवमपि भवितुमर्हति। अलिङ्गानां नियतलिङ्गानाम्, अलिङ्ग नाम अव्ययानि वर्तन्ते, येषां लिङ्गं नास्त्येव, कस्मिन्नपि लिङ्गे प्रयोगः न भवति। पुनः नियतलिङ्गानि प्रातिपदिकानि यानि भवन्ति, नियतलिङ्गानामपि यथा कृष्णः, श्रीः, ज्ञानम् इत्यादयः। तर्हि अलिङ्गानां नियतलिङ्गानां प्रथमाविभक्तिः भवति। कस्मिन्? प्रातिपदिकार्थमात्रे। अनियतलिङ्गानां प्रथमाविभक्तिः भवति। अनियतलिङ्गानां प्रातिपदिकानां प्रथमाविभक्तिः कथं भवति? लिङ्गमात्राधिक्ये, यतोहि तेषां लिङ्गस्य निर्धारणं नास्ति, अतः अनियतलिङ्गाः वर्तन्ते। वचनं किं? वचनं परिमाणः, संख्या, आदेशः, धातुः। वचनं तु संख्या अस्ति, एतस्य उत्तरं भवति संख्या। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे का विभक्ति? प्रथमा। सरलः प्रश्नः अस्ति, बहुत्र परीक्षासु अपि आगच्छति, शिक्षाशास्त्री प्रवेशिका परीक्षायां। संबोधने का विभक्तिः? संबोधने, संबोधनं यत्र संबोधनं नाम किं? स्वाभिमुखीकरणं। यदि कश्चन गच्छति, अहम् आह्वयामि हे राम, तर्हि तस्य मुखेन सह मम मुखस्य मेलनं भवति। तर्हि स्वाभिमुखीकरणं संबोधनम् इति उच्यते। संबोधने का विभक्तिः? प्रथमा भवति। हे राम अत्र केन सूत्रेण प्रथमा? तर्हि हे राम इति संबोधनचिह्नः वर्तते। राम इत्यत्र उत्तरवर्ति चिह्नः, संबोधनचिह्नः। तर्हि संबोधनं संबोधने च इति सूत्रेण अत्र प्रथमा विभक्ति भवति। अग्रे चलामः। कारके इति सूत्रं वर्तते। भवन्तः किञ्चित् लिखन्तु यदि आवश्यकं।
नास्ति चेत् एतत् भवन्तः डौन्लोड् कृत्वा स्थापयन्तु भवतां समीपे। प्रमुखाः प्रश्नाः सन्ति परीक्षायाः पूर्वम् एकवारं यदि पश्यन्ति तर्हि पुस्तकं तु नावश्यकं, प्रत्येकमपि सूत्रं वार्तिकं सर्वेपि नाम अत्र अनुसृताः सन्ति, सर्वेपि अत्र अन्तर्भावाः भवन्ति, नाम सर्वेषाम् अन्तर्भावः भवति एव अत्र। कारके इति सूत्रं कीदृशं सूत्रमस्ति, संज्ञासूत्रम्, अधिकारसूत्रं, परिभाषासूत्रं, विधिसूत्रं, तर्हि तत् अत्र अधिकारसूत्रम् अस्ति। कारके इति अधिकृत्य इति लिखति, तर्हि अधिकारः नाम उत्तरोत्तरगमनं, तर्हि अधिकारसूत्रमस्ति कारके इति। अग्रे चलामः। कर्तुरीप्सिततमं कर्म कीदृशं सूत्रं, यतोहि कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्मसंज्ञा विधीयते, तर्हि संज्ञासूत्रम् अस्ति। तदनु कर्तुरीप्सिततमं कर्म इति सूत्रेण का संज्ञा विधीयते, करण अपादान अधिकरण कर्म, अत्र सूत्रे कर्म इति अस्ति, अतः सरलं भवति कर्म इति। अनभिहिते कर्मणि का विभक्ति, अनभिहिते नाम अनुक्ते अप्रधाने, तर्हि अनभिहिते कर्मणि का विभक्तिः, अनभिहिते कर्मणि अनुक्ते कर्मणि द्वितीया, कर्तुरीप्सिततमं कर्म इति सूत्रेण। अभिहिते कर्मणि का विभक्तिः, अभिहिते नाम प्रधाने अथवा उक्ते, यदा कर्म उक्तं भवति क्रियया तर्हि तदानीम् अभिहिते कर्मणि प्रथमा भवति, परन्तु केन सूत्रेण प्रथमा भवति, प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा। यदि प्रश्नः आगच्छति अभिहिते कर्मणि केन सूत्रेण प्रथमा भवति, तर्हि प्रथमा केन सूत्रेण, प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रेण। अनभिहितं नाम किम्, अप्रधानम् अनुक्तं गौणम् उपरोक्तं त्रयं, तर्हि वस्तुतः अत्र गौणमिति प्रधानस्य विपरीतत्वेन गृहीतमस्ति, यत्र उभयोः ग्रहणं भवति तन्न, यथा कथितं च इति सूत्रेण, तर्हि अप्रधानमपि भवति अनुक्तमपि भवति गौणमपि भवति, तर्हि उपरोक्तत्रयम् एतत् उत्तरं साधु भवति। तर्हि अनभिहितं नाम अप्रधानम् अनुक्तं गौणम् इति। हरिः सेव्यते, अत्र कर्मणः अभिधानं कथं भवति, वस्तुतः अभिधानं कर्मणः कृत् तद्धित समास, प्रायः कृत् तद्धित समास इत्यनेन भवति। तिङ् कृत् तद्धित समासैः इति उच्यते, तर्हि तिङ्गा कृता तद्धितेन समासेन अत्र हरिः सेव्यते इति अस्ति, तर्हि पश्यतु हरिः हरिं सेवते, वस्तुतः लक्ष्मीः हरिं सेवते, परन्तु यदा कर्म उक्तं भवति तदानीं प्रथमा भवति हरिः सेव्यते भविष्यति, तर्हि हरिः सेव्यते इत्यत्र कस्य केन भवति कर्मणः अभिधानं, तिङ्गा, तिङन्तं पदं सेवते इति, अतः तिङ्गा। लक्ष्म्या सेवितः, अत्र कर्मणः अभिधानं कथं भवति, लक्ष्म्या सेवितः, तर्हि अत्र लक्ष्म्या सेवितः कः, लक्ष्म्या सेवितः कः अस्ति, हरिः, तर्हि अत्र सेवितः इति क्त प्रत्ययान्तं वर्तते, क्त, तर्हि क्त इति तिङ् नास्ति, तर्हि तिङ् नास्ति चेत् किं, यदि तिङ् न भवति न तिङ् अतिङ्, तर्हि कृदतिङ् इति सूत्रेण कृत् भवति, अतिङ् यः प्रत्ययः सः कृत् वर्तते, तर्हि अत्र लक्ष्म्या सेवितः इत्यत्र कर्मणः अभिधानं केन भवति, कृता भवति। प्राप्तानन्दः, अत्र कर्मणः अभिधानं कथं भवति, अत्र समासेन भवति, प्राप्तानन्दः इत्यत्र सतेन क्रीतः, सतेन नाम सतेन रूप्यकैः, यदि भवान् किमपि क्रीणति, वस्तु इदानीम् एकं पुस्तकं क्रीतम् अस्ति, तर्हि सतेन क्रीतं पुस्तकं, तर्हि तत् सत्यम् इति उच्यते। यदि सतेन क्रीतः घटः, एकः घटः सतेन रूप्यकैः क्रीतः, तर्हि सः घटः सत्यः इति कथ्यते, तर्हि अत्र सत्यः सतेन क्रीतः इति, अत्र कर्मणः अभिधानं केन भवति, तर्हि अत्र सत्यः यत् अस्ति अत्र तद्धितेन भवति। विषवृक्षः अपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम्, अत्र विषवृक्षः इति कर्मणः अभिधानं भवति, निपातेन तद्धितेन तिङ्गा समासेन, तर्हि अत्र निपातेन भवति। निपातं नाम किं, स्वरादिनिपातम् अव्ययं, तर्हि अव्ययं यत् अस्ति अत्र पश्यतु, अव्ययं कुत्र अस्ति, छेत्तुम् इति तुमुन् पदमस्ति, पुनः संवर्ध्य इति ल्यवन्तं पदमस्ति, तर्हि संवर्ध्य छेत्तुम् इति पदद्वयं
निपातं वर्तते तर्हि निपातेन अत्र अभिधानम् अस्ति क्वचित् निपातेनापि अभिधानम् इति उच्यते कुत्रचित् नाम यत् अभिधानं नाम किम् उक्तम् अभिहितम् इत्यस्य वस्तुतः अभिधानं नाम अभि उपसर्गपूर्वक धा धातु ल्युट् प्रत्यय धास्थाने क्त प्रत्यय योगे धास्थाने हि आदेशः भवति अभिहित इति अभिहितम् अभिधानं समानमेव तर्हि अभिधानं नाम अत्र उक्तं कर्मणः अभिधानं केन भवति निपातेन भवति निपातं नाम अव्ययम् अत्र अव्ययं किमस्ति छेत्तुं पुनः संवर्ध्य इति प्राप्तानन्दः इत्यस्य विग्रहवाक्यं वर्तते एतस्य विग्रहवाक्यं किमस्ति प्राप्तः आनन्दः येन सह प्राप्तानन्दः अथवा प्राप्तः आनन्दः यं सह प्राप्तानन्दः अथवा प्राप्तः आनन्दः यस्मै सह प्राप्तानन्दः अथवा प्राप्तः आनन्दः यस्य सह प्राप्तानन्दः तर्हि एतस्य उत्तरं भविष्यति प्राप्तः आनन्दः यं सह प्राप्तानन्दः इति अग्रे चलामः ग्रामं गच्छन् तृणं स्पृशति तृणम् इत्यत्र कर्मसंज्ञां विदधाति वस्तुतः अत्र विदधाति इति भवति टङ्कणे दोषः अस्ति धाति विदधाति विधानं करोति इत्यर्थः तर्हि किं सूत्रं विदधाति ग्रामं गच्छन् तृणं स्पृशति अत्र तथा युक्तं च अनिप्सितम् अकथितं च अभिनिवेशश्च कर्तुरीप्सितं कर्मम् इति चत्वारि सूत्राणि सन्ति परन्तु अत्र तृणम् इति अभीष्टं नास्ति अनिप्सितं वर्तते तर्हि अत्र कर्मसंज्ञा तथा युक्तं च अनिप्सितम् इति नाम इप्सितम् अस्ति ग्रामगमनं परन्तु तृणं स्पृशति तर्हि इप्सिततमवत् क्रियया यदि अनिप्सितं कारकं युक्तं भवति तर्हि तत्र कर्मसंज्ञा भवति कर्मसंज्ञां न विदधाति किं सूत्रं तर्हि अत्र कर्मसंज्ञां न विदधाति अनुर्लक्षणे वस्तुतः अनुर्लक्षणे कर्मप्रवचनीयसंज्ञां विदधाति तदनन्तरं कर्मप्रवचनीययुक्ते द्वितीया इति तत्र द्वितीयविधानं क्रियते परन्तु अनुर्लक्षणे इति कर्मप्रवचनीयसंज्ञां विदधाति न तु कर्मसंज्ञा अविवक्षितकारकस्य कर्मसंज्ञां विदधाति अविवक्षितकारकस्य कर्मसंज्ञाविधानं केन भवति तर्हि यत्र कारकं विवक्षितं न भवति अविवक्षितं भवति अविवक्षितं नाम किम् अकथितं तर्हि अकथितं च सूत्रेण अविवक्षितकारकस्य कर्मसंज्ञा भवति नाम यत्र अन्यत् कारकम् आवश्यकमासीत् परन्तु तस्य कारकस्य अविवक्ष्यायां कर्मसंज्ञा विधीयते अनेन अकथितं च सूत्रेण अकथितं च सूत्रे कति धातवः पठिताः सन्ति दुह्या चपच दण्डरुद्धि प्रच्छीचि ब्रूसा सुजिमत्थमूषां कर्मयुक्साद् अकथितं तथा स्यान्निह्रीकृष्वहाम् इति तर्हि तत्र उपरि 12 धातवः सन्ति अधः निह्रीकृष्वः इति 4 धातवः पठिताः सन्ति तर्हि आहत्य कति धातवः पठिताः सन्ति 16 धातवः पठिताः सन्ति अकथितं च सूत्रे पठितः नास्ति दुः वः शास भिक्षि भिक्षि इति पठितः नास्ति वस्तुतः भिक्षि अर्थनिबन्धने यं संज्ञा इत्यत्र याचनार्थकधातुः अस्ति अतः भिक्षि इति प्रयोगे अपि तत्र अकथितं च सूत्रस्य प्रवृत्तिः भवति परन्तु भिक्षि धातुः भिक्ष्यते इति धातुः भिक्षि धातुः न पठितः अकथितं च सूत्रेण तदनन्तरं वृक्षम् अवचिनोति फलानि इति वाक्ये वृक्ष इत्यत्र कर्मसंज्ञां विदधाति वृक्षम् अवचिनोति फलानि अत्र कर्मसंज्ञा वृक्ष इत्यत्र वस्तुतः वृक्षात् चिनोति फलानि बालकः वृक्षात् फलं चिनोति वृक्षात् इति पञ्चमी भवेत् परन्तु अपादानकारकस्य अविवक्षायां सत्यां तत्र अकथितं च सूत्रेण कर्मसंज्ञा विधीयते तर्हि अकथितं च इति सूत्रस्य प्रवृत्तिः तत्र भवति माता तण्डुलान् ओदनं पचति अत्र गौणकर्म वर्तते गौणकर्म किमस्ति गौणकर्म नाम किं यत्र अन्यत् कारकम् आसीत् परन्तु अकथितं च सूत्रेण तत्र कर्मसंज्ञा भवति तर्हि तत् कर्म गौणकर्म इति कथ्यते तर्हि माता तण्डुलैः ओदनं पचति वस्तुतः परन्तु तण्डुलैः इति करणस्य करणकारकस्य अविवक्षा भवति कर्म तत्र भवति तर्हि अत्र तण्डुलः इति पदं तण्डुलान् यत् अस्ति द्वितीया तत् गौणकर्म अस्ति ओदनं तु मुख्यकर्म वर्तते कैः योगे देशः कालः भावः गन्तव्यः अध्वा च कर्मसंज्ञकं भवति विशेषणैः सकर्मकधातुभिः अकर्मकधातुभिः कर्तृभिः तर्हि अकर्मकधातुभिः योगे देशः कालः भावः गन्तव्यः अध्वा च कर्मसंज्ञकं भवति किं शुद्धं देवदत्तः कुरुषु स्वपीति देवदत्तः कुरुणां स्वपीति
देवदत्तः कुरुभिः स्वपीति, देवदत्तः कुरुन् स्वपीति। तर्हि अत्र स्वपीति इति स्वपि इति क्रियापदं स्वप्। तर्हि स्वपीति क्रियापदं यदस्ति तत् अकर्मक वर्तते, सेते इत्यर्थे, शयनं करोति। तर्हि स्वपीति अकर्मक धातुभिः योगे अत्र देशवाचकः शब्दः अस्ति कुरु, तर्हि तत्र कर्मसंज्ञा भवति, बहुवचने द्वितीयायां कुरुन् इति भवति। तर्हि उत्तरं भवति देवदत्तः कुरुन् स्वपीति, शुद्धं रूपं। बहवः न जानीयुः व्याकरणेतर छात्राः गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्तासणौ। गत्यर्थक बुद्ध्यर्थक प्रत्यवसान नाम भक्षणार्थक शब्दकर्मक अकर्मक एतेषां धातूनाम् अणिकर्ता, अण्यन्त अवस्थायां यः कर्ता, अणिकर्ता अणौ कर्म। साधारण पठति अणि, अणि नास्ति पठ, तर्हि पठति मध्ये यः कर्ता छात्रः पठति। अणौ यदि पठ धातोः अणिच् प्रत्ययः भवति तर्हि पाठयति, तर्हि शिक्षकः पाठयति, परन्तु छात्रः कर्ता आसीत् पठति इत्यस्य, इदानीं कर्म शिक्षकः छात्रं पाठयति। तर्हि अणिकर्ता सणौ किं भवति? वस्तुतः गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्ता सणौ इति सूत्रस्य निषेधं न करोति। निषेधम् इति टङ्कणदोषः अस्ति। निषेधं न करोति किं सूत्रं? निवह्योर्न आदिखाद्योर्न नियन्तृकर्तृकस्य बहेरनिषेधः वक्षेरहिंसार्थस्य न। तर्हि एतस्य निषेधं तु एतानि त्रीणि अपि वार्तिकानि कुर्वन्ति, परन्तु नियन्तृकर्तृकस्य बहेः अनिषेधः इति अस्ति, तर्हि एतत् निषेधं न करोति। वाहान् श्रुतः इति अस्ति। एतेषु अण्यन्तं नास्ति। अण्यन्तम् एणी नास्ति चेत् अण्यन्तं, तर्हि अण्यन्तं नास्ति इति वदति। तर्हि ददाति, ददाति इत्यत्र अणि नास्ति, दापयति भवति चेत् अण्यन्त भवति। तर्हि ददाति अण्यन्त वर्तते, खादति अण्यन्त वर्तते, शेते अण्यन्त वर्तते, परन्तु गमयति एण्यन्त अस्ति। तर्हि अण्यन्तं नास्ति, गमयति। एण्यन्तं नास्ति इति एण्यन्तं दर्शयति, वाहयति, पाठयति, पचति। तर्हि एतत् त्रयं दर्शयति, वाहयति, पाठयति अत्र अणिच् प्रत्ययः अस्ति। एणि, एणि अन्ते यस्य सः अण्यन्त, तर्हि न अण्यन्त अण्यन्त, तर्हि अण्यन्तं नास्ति, पचति, अण्यन्त वर्तते। अधिसिंस्थासां कुत्र कर्मसंज्ञा भवति? आधारे कर्मसंज्ञा भवति। कर्तरि, करणे, अपादाने, आधारे। तर्हि आधारे, आधारे वस्तुतः अधिकरणे सप्तमी भवति, परन्तु आधारे अधिसिंस्थासां कर्मसंज्ञा भवति। अधिसिंस्थासां कर्म इत्यत्र न गृह्यते। अधिशेते, अधिगच्छति, अध्यास्थे, अधितिष्ठति। तर्हि अत्र अधि उपसर्गपूर्वक धातुत्रयम् अस्ति। सिङ् धातु सेते, पुनः स्था धातु तिष्ठति, आस धातु आस्ते। तर्हि अत्र अधिसिंस्थासां कर्म इत्यत्र किं भवति? अधिसेते, अधियास्ते, अधितिष्ठति इत्यत्र तु ग्रहणम् अस्ति, परन्तु अधिगच्छति इत्यत्र न भवति। अभिनिविशति सन्मार्गम्। अत्र आधारस्य कर्मसंज्ञा केन सूत्रेण विधीयते? तर्हि अभिनिविशते सन्मार्गं। तर्हि अभिनिविशते, अभि उपसर्ग नि उपसर्गपूर्वक विष धातु। पश्यतु कुत्र अस्ति तथा ऋक्रोरन्यत्रसं न भवति, उपन्यध्यायां वसा न भवति, अधिसिंस्थासां कर्म न भवति, अभिनिविशश्च इति एतत् शुद्धं भवति। तदनन्तरं देवदत्तः भृत्यं कटं करोति, कारयति इति अस्ति। अत्र आधारस्य कर्मसंज्ञा केन सूत्रेण भवति? आधारस्य कारयति इति अस्ति। क्रू धातु कुत्र अस्ति पश्यतु, क्रू धातु। तर्हि हृक्रोरन्यतरस्याम् इत्यत्र क्रू धातु अस्ति। ह्रू पुनः क्रू उभयोः विकल्पेन भवति। तर्हि देवदत्तः भृत्यं कटं कारयति, देवदत्तः भृत्येन कटं कारयति इति उभयं भवति, शुद्धम्। बालकः गृहम् अधितिष्ठति। अत्र आधारस्य कर्मसंज्ञा केन सूत्रेण भवति? अत्र आधारस्य कर्मसंज्ञा अधितिष्ठति, अधि उपसर्गपूर्वक सिंस्थास आसम्, स्थिंस्थ आस इत्येतेषां धातूनां कर्मसंज्ञा भवति आधारे। तर्हि अधिसिंस्थासां कर्म इति सूत्रेण अत्र अधितिष्ठति इति योगे गृहे इति आधारस्थाने गृहम् इति भवति कर्म। तदनन्तरं द्वितीया हरिः वैकुण्ठम् अधिवसति।
अत्र आधारस्य कर्मसंज्ञा केन सूत्रेण? पश्यतु अत्र अधिवसति इति अस्ति, अधि प्लस वस्। तर्हि बहवः अत्र दोषं कुर्वन्ति, अधिसिङ् स्थासां कर्म कुर्वन्ति, परन्तु अधि उपसर्गपूर्वक स्था सिङ् स्था आस इति धातुत्रयमेव गृहीतं, वस् धातु न गृहीतम् अधिसिङ् स्थासाम् इत्यत्र। तर्हि अधि उपसर्गपूर्वक वस् धातोः योगे कथम् आधारस्य कर्मसंज्ञा भविष्यति? उपन्वाध्यायां वसः इति, उप अनु अधि उपसर्गपूर्वक वस् धातु। तर्हि अत्र किं शुद्धं भवति? उपान्वध्यां वशः इति सूत्रेण आधारस्य कर्मसंज्ञा। किं शुद्धं नास्ति? कृष्णम् उभयतः गोपाः, कृष्णं सर्वतः गोपाः सन्ति, कृष्णं परितः गोपाः सन्ति, कृष्णम् उपरि गोपाः सन्ति। तर्हि शुद्धं किं भवति? वस्तुतः शुद्धं तु त्रयमेव अस्ति, एतत् त्रयमपि प्रथमत्रयम्, एतत् त्रयं शुद्धं, परन्तु एतत् अशुद्धं वर्तते। कृष्णम् उपरि, उपरि योगे षष्ठी, यथा वृक्षस्य उपरि वानरः अस्ति तथैव कृष्णस्य उपरि गोपाः सन्ति भवति चेत् सम्यक्, परन्तु अत्र कृष्णम् उपरि इति द्वितीया अस्ति, तर्हि अशुद्धं वर्तते, शुद्धं नास्ति। एतादृशः प्रश्नः शिक्षाशास्त्रीप्रवेशे परीक्षायां तु अवश्यम् आगच्छेयुः। टीजीटी परीक्षायां यूपी टीजीटी मध्ये बहुवारं पृच्छति शुद्धम् अशुद्धं वाक्यं। किं शुद्धं? बुभुक्षितं न प्रतिभाति किञ्चित्, बुभुक्षितं न प्रतिभाति किञ्चित्, बुभुक्षिते न प्रतिभाति किञ्चित्, बुभुक्षिताय न प्रतिभाति किञ्चित्, बुभुक्षितः न प्रतिभाति किञ्चित्। तर्हि पश्यतु, अत्र द्वितीया, अत्र सप्तमी, अत्र चतुर्थी, अत्र बुभुक्षितः प्रथमा। तर्हि प्रति इति अस्ति, प्रतियोगे अभितः परितः समया निकषा हा प्रतियोगेपि द्वितीया विभक्ति। तर्हि द्वितीया यत्र तत्र शुद्धं वर्तते। एतद्योगे द्वितीया न भवति, उपरि उपरि अभितः धिक् अधः, तर्हि अधः योगे द्वितीया न भवति, अधः योगे षष्ठी। उपरि उपरि अध्यधि अधोधः लोकम् उभसर्वतसो कार्याधिगुपर्यादिषु त्रिषु द्वितीयां मृडितान्तेषु ततोऽन्यत्रापि दृश्यते इति कारिका वर्तते। उभयतः सर्वतः धीक् उपरि उपरि अधोधः अध्यधि एतेषां पदानां योगे द्वितीया विभक्ति भवति, परन्तु तत्र अधः इति पदमस्ति, एकवारम् अधः भवति चेत् षष्ठी, अधः एकवारम् अस्ति चेत् षष्ठी, परन्तु अधः अधः इति वारद्वयं भवति चेत् अधोधः इति, तर्हि अत्र द्वितीया। तथैव उपरि अस्ति चेत् षष्ठी, उपरि उपरि भवति चेत् द्वितीया। अनुकर्मप्रवचनीयसंज्ञं न भवति। कुत्र अनुकर्मप्रवचनीय न भवति? तत्र अनु इति यत् अस्ति पदं प्रादिषु गण्यते, अनु इति धातुयोगे उपसर्गः भवति, तर्हि तत् कर्मप्रवचनीयं कुत्र न भवति इति प्रश्नः द्रष्टव्यः। कर्मप्रवचनीयसंज्ञं भवति इति न पृच्छति, न भवति, कुत्र न भवति? लक्षणे, अधिके, तृतीयार्थे, हीने, तर्हि एतस्य उत्तरं भवति अधिके। अधिके तु उप इत्यस्य कर्मप्रवचनीयसंज्ञा भवति, उपोधिके च, उप इति हीने अधिके उभयत्र कर्मप्रवचनीयसंज्ञं भवति। तर्हि लक्षणे, तृतीयार्थे, हीने, त्रिषु अपि स्थलेषु अनुकर्मप्रवचनीयसंज्ञं भवति। लक्षणे इत्थं भूताख्यानभागवीप्सासु कर्मप्रवचनीयसंज्ञं न भवति इति अस्ति। तर्हि कुत्र कर्मप्रवचनीयसंज्ञा न भवति? प्रति, परि, अनु, अव इति। तर्हि लक्षणे इत्थं भूताख्यानभागवीप्सासु प्रति अत्र कर्मप्रवचनीयसंज्ञं न भवति इति अस्ति। तर्हि तत्र लक्षणे इत्थं भूताख्यानभागवीप्सासु प्रति पर्यनवः इति अस्ति। तर्हि तत्र प्रति, परि, पुनः अनु इति अस्ति। अनु इत्यस्य बहुवचनम् अन्वः इति अस्ति। प्रति च परि च अनु च प्रतिपर्यन्वः, यथा गुरुः गुरुगुरवः तथैव, परन्तु अव इति नास्ति। तर्हि अव इत्यस्य कर्मप्रवचनीयसंज्ञा न भवति अनेन सूत्रेण। अभिकर्मप्रवचनीयसंज्ञं न भवति। कुत्र अभिकर्मप्रवचनीयसंज्ञं न भवति? अभिकर्मप्रवचनीयसंज्ञं कुत्र न भवति? तर्हि तत्र एकं सूत्रमस्ति अभिरभागे इति। अभागे कर्मप्रवचनीयसंज्ञं भवति, परन्तु कुत्र न भवति? भागे न भवति। तर्हि लक्षणे अभिकर्मप्रवचनीयसंज्ञा भवति, इत्थं भूताख्याने भवति, विप्सायां भवति, परन्तु भागे इति न भवति। भागे इत्यत्र कर्मप्रवचनीयसंज्ञा न भवति। तर्हि तस्य उत्तरं भवति भागे। कालाध्वनोः अत्यन्तसंयोगे का विभक्तिः स्यात्? यदा कालाध्वनोः अत्यन्तसंयोगे
कालवाचकस्य अध्ववाचकस्य अत्यन्तसंयोगः यदि अस्ति तर्हि तत्र का विभक्तिः भवति, द्वितीया विभक्तिः भवति। एवं क्रमेण अत्र परीक्षा सम्पन्ना भवति, नाम प्रश्नाः समाप्ताः भवन्ति। भवतां परीक्षायामपि एतादृशाः प्रश्नाः आगमिष्यन्ति, भवन्तः किञ्चित् ससावधानं पठन्तु। भवतां सर्वेषां कृते शुभकामनाः सन्ति। यदि भवन्तः कारकं पठितुम् इच्छन्ति, मम चैनल् मध्ये सम्पूर्णमपि कारकप्रकरणं संस्कृतभाषया पाठितं वर्तते। भवन्तः प्लेलिस्ट् प्रति गच्छन्तु, कारकम् इति लिखितमस्ति, तत्र सर्वे प्रायः 80 वीडियोस् तत्र सन्ति। भवन्तः सब्स्क्रैब् कुर्वन्तु। यदि भवन्तः इच्छन्ति मम परिश्रमः अन्येषां कृते लाभाय अस्ति, अन्येपि उपकृताः भविष्यन्ति, तर्हि कृपया अन्येभ्यः मित्रेभ्यः छात्रेभ्यश्च प्रेषयन्तु, एतत् शेर् कुर्वन्तु। यदि वीडियो सम्यक् अस्ति तर्हि लैक् कुर्वन्तु। यदि भवन्तः एतादृशं पुनः पुनः प्राप्तुम् इच्छन्ति, कक्षां प्रति आगन्तुम् इच्छन्ति, नूतनांशान् ज्ञातुम् इच्छन्ति, संस्कृते अग्रे गन्तुम् इच्छन्ति, तर्हि मम चैनल् सब्स्क्रैब् कुर्वन्तु। अहं पूर्वं न उक्तवान्, परन्तु इदानीं किमर्थं वदामि, परीक्षायां भवतां भागग्रहणं सम्यक् स्यात्, भवतां सफलता अवश्यं भवेत् इति मम आशा वर्तते। अहम् आशासे यत् ईश्वरस्य आशीर्वादेन भवन्तः सर्वेपि सफलाः भवन्तु। पुनः एकम् अत्र भवन्तः यदि इच्छन्ति, एतत् प्रश्नपत्रं भवन्तः स्वयमपि समाधातुं शक्नुवन्ति। डिस्क्रिप्षन् मध्ये एतस्य लिङ्क् वर्तते, भवन्तः तत्र गत्वा लिङ्क् प्रति गच्छन्तु, तत्र भवतां नाम इत्यादिकं दत्त्वा परीक्षां लिखन्तु। अनेन भवतां मूल्याङ्कनं भविष्यति। अस्तु, भवतां सर्वेषां कृते हार्दाः शुभकामनाः। पश्यामः अत्र किम् अस्माकम् इदानीं कति प्रश्नाः समाहिताः अथवा कति शुद्धानि कति अशुद्धानि वर्तन्ते, एकवारम् अवलोक्य विरमामि। एकवारं पश्यामः। पश्यतु, तर्हि प्रश्नाः समाहिताः सन्ति, अत्र सब्मिट् कुर्मः। पश्यामः। तर्हि सब्मिट्, तर्हि व्यू स्कोर् अत्र 50तः 50 स्वयमेव अहं निर्मितवान्, अतः मम 50 प्रश्नाः नाम सम्यक्तया मया समाहिताः सन्ति। भवन्तः अपि प्रयासं कुर्वन्तु, प्लेलिस्ट् मध्ये कारकं पठन्तु, परीक्षां लिखन्तु। डिस्क्रिप्षन् बाक्स् मध्ये अहम् एतस्य लिङ्क् प्रेषयामि, प्रत्येकमपि प्रश्नः भवतां पार्श्वे भविष्यति। अस्तु, स्क्रीन्शाट् इत्यस्य आवश्यकता अपि न भविष्यति, भवतां पार्श्वे एव एतत् सर्वं भविष्यति। अस्तु मित्राणि, जयतु भारतं, जयतु संस्कृतं। वयं पुनर्मिलामः। धन्यवादाः।